नमस्ते। हरि ओम आचार्य। नमस्ते। नमस्ते आचार्य। नमस्ते आचार्य। नमस्ते आचार्य। नमस्ते आचार्य। श्री गुरुभ्यो नमः। हरि ओम। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये। ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽपि नेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। गतवर्गे भगवतः श्रीकृष्णस्य अवतार विषयाः अस्माभिः ज्ञाताः। अपि च तत्र गर्गाचार्यः आगत्य भगवतः नामकरणं कृतवान्। तत्र कृष्णः इति नाम कियत् अन्वर्थमासीत् इत्यपि वयं ज्ञातवन्तः। तदनन्तरं भगवान् यदर्थं तत्र अवतीर्णः तादृशाः बाललीलाः कर्तुम् आरभते। देवानां कश्चन नियमः वर्तते। यदा मनुष्येषु ते अवतारं कुर्वन्ति मनुष्याः इव ते व्यवहारं कुर्वन्ति। भगवानपि तथैव। भगवतः सर्वेपि व्यवहाराः तादृशाः एव भवन्ति। अस्मान् उपदेष्टुम् अस्माकं जीवनं कथं भवेत् इति उपदेष्टुं भगवान् अवतरति। तर्हि अस्माकं गृहेषु बालकाः कथं भवेयुः? बालकाः कथं भवेयुः? वयं यङ्कञ्चन बालकं चतुरं बालकं पश्यामश्चेत् वयं वदामः अयं बालकः कृष्णः इव वर्तते, बालकृष्णः इव वर्तते इति। नाम कृष्णः इत्युक्ते परिपूर्णता वर्तते। कृष्णस्य अवतारे पूर्णता अस्ति। सर्वाः अपि लीलाः कृतवान्, तथापि अहं सामान्यः मनुष्यः नास्मि इत्यपि भगवान् सूचयति। मनुष्याः यद्यत् कुर्वन्ति तत्सर्वमपि करोति, कृत्वा च अस्मान् एतत् सूचयति अहं भवादृशः नास्मि, अहं विलक्षणः अस्मि। किमर्थं वदामि इत्युक्ते भगवतः बाललीलाः वयं पश्यामः। तर्हि सर्वोऽपि एवं चिन्तयति मम पुत्रः अपि कृष्णः इव भवेत्। अनन्तरं यदा सः युवा भवति तदापि तस्य जीवने कापि समस्या नास्ति। अस्माकं जीवनं पश्यामः, समानतया कृष्णस्य जीवनमपि पश्यामः। अस्माकं जीवने एवम् अनुभवः वर्तते। मम बाल्ये बहु समीचीनमासीत्, सर्वं लभ्यते स्म, गृहे यद्यद् अपेक्षितं तत्सर्वं लभ्यते स्म,
परन्तु यदा अहं युवा जातः इदानीं मम गृहे किमपि नास्ति अथवा क्लेशः अस्ति, उद्योगः न लभ्यते अथवा उद्योगः अस्ति विवाहः न भवति, विवाहः अपि जातः परन्तु सन्ततिः नास्ति, सर्वमस्ति पर्याप्तं धनं मम समीपे नास्ति, एवं यौवने केचन क्लेशाः भवन्ति। भवतु कश्चन पुरुषः एवमस्ति, सः बाल्येपि सम्यक् जीवनम् अनुभूतवान्, यौवनेपि अनुभूतवान्, परन्तु वृद्धावस्थायां तु सर्वे खिन्नाः भवन्ति। सर्वसमृद्धिः अस्ति, तथापि जीवने काचित् न्यूनता अनुभूयते। का न्यूनता इत्युक्ते सर्वमपि सम्यक् अस्ति परन्तु मम पुत्रः मम वचनं न शृणोति, तस्य पत्न्याः एव वचनं शृणोति इति सर्वे एवमेव वदन्ति। तर्हि सर्वमस्ति चेदपि काचित् न्यूनता अस्माकं जीवने अनुभूयते, परन्तु कृष्णस्य जीवनं यदि पश्यामः तत्र समग्रता वर्तते। बाल्ये सर्वविधं सौलभ्यमासीत्, यदा युवा जातः तदा कृष्णस्य विवाहः न जातः इति नास्ति। यत्र कुत्रापि गच्छति चेत् कश्चन विवाहः भवति। एवं युद्धार्थं गच्छति, काञ्चन स्त्रियं पत्नीरूपेण आनयति, अनन्तरं विवाहः जातः परन्तु सन्ततिः नास्ति। सः 16 स्त्रीसहस्रेशः, नाम 16 स्त्रीणां पतिः आसीत्। सर्वाः अपि पत्नीः सः समानतया एव पश्यति स्म, अतः एव सर्वास्वपि स्त्रीषु दशाबलाः 10 पुत्रान् जनयति। सन्ततिः नास्ति इति दुःखं नास्ति, धनं नास्ति इति दुःखं नास्ति। किमर्थं? सः कुत्र वसति? द्वारकापट्टणे वसति। भवन्तः जानन्ति वा न वा? जानन्तु, इदानीं समग्रं द्वारकापट्टणं सुवर्णमयमासीत्। सुवर्णमये पट्टणे वसति, तत्र धनस्य का चिन्ता अस्ति? तर्हि विवाहः न जातः इति चिन्ता नास्ति, धनं नास्ति इति चिन्ता नास्ति, सन्ततिः नास्ति इति चिन्ता नास्ति। तर्हि एका अवस्था अस्ति खलु, दुरवस्था अवस्था या वृद्धावस्था, तत्र सर्वमस्ति चेदपि चिन्ता भवति, किमपि नास्ति किमपि नास्ति। तस्मिन् काले यत्र कुत्रापि भवन्तः राज्यपरिवर्तनं पश्यन्ति चेत्, अधिकारपरिवर्तनं पश्यन्ति चेत् तस्य पृष्ठभागे कृष्णः अस्ति। यथा मथुरापट्टणे कंसः आसीत्, कंसः मृतः, तदनन्तरं तस्य स्थाने अक्रूरः उपविष्टः। अत्र कारणं कः? कारणं श्रीकृष्णः। श्रीकृष्णः एव अक्रूरं तस्मिन् स्थाने उपवेशयति। अनन्तरं जरासन्धः मृतः, तस्य स्थाने तस्य पुत्रः सहदेवः तत्र सिंहासनम् अधिरोहति। तत्र कारणं कः? कृष्णः। नरकासुरस्य वधः भवति, तत्र भगदत्तः तस्मिन् सिंहासने उपविष्टः भवति। तत्र कारणं कः? कृष्णः। कौरवाणां संहारः भवति, तदनन्तरं तत्र पाण्डवाः राज्यपालनं कुर्वन्ति। तत्र कारणं कः? परिवर्तनं भवति चेत् तत्र पृष्ठभागे कृष्णः अस्ति। अनेन एतत् वयं ज्ञातुं शक्नुमः, तस्मिन् काले सर्वेपि राजानः श्रीकृष्णस्य वचनं पालयन्ति स्म। श्रीकृष्णः यद् वदति तदेव ते अनुतिष्ठन्ति स्म। एवं रीत्या परिपूर्णं जीवनं यापयित्वा, भवन्तः इच्छन्ति चेदपि एतादृशं जीवनं भवद्भिः यापयितुं न शक्यते।
इति अहं सर्वेभ्यः मनुष्येभ्यः विलक्षणः विशिष्टः अस्मि इति श्रीकृष्णः स्वकीय अवतारेण अस्मान् बोधितवान् अस्ति। तादृशः कृष्णः, यः कृष्णः समग्रां भगवद्गीतां प्रपञ्चं प्रति उपादिशत्, तादृशः श्रीकृष्णः शिशुः इव कदाचित् रोदति, रोदनं करोति। किमर्थं रोदनं करोति? रत्नस्थले जानुचरः कुमारः सङ्क्रान्तमात्मीयमुखारविन्दम् आदातु कामः तदलाभखेदात् विलोक्य धात्री वदनं रुरोध। बाल्यावस्थायां बालकाः पद्भ्यां सञ्चारं कुर्वन्ति। चरणयोः गमनं कर्तुं तेषां सामर्थ्यं न भवति इति कारणेन ते चरणाभ्याम् एवं पादाभ्यां च सञ्चारं कुर्वन्ति। तस्य कृते संस्कृते वदन्ति रिङ्खणम् इति वदन्ति। रिङ्खणं रिङ्खणं कृष्णः कुर्वन् आसीत्। नन्दगोपस्य गृहे भूमिः रत्नमयी भूमिः अस्ति। तर्हि तत्र सः यदा एवं रिङ्खणं कुर्वन् गच्छति तदा रत्नमय्यां भूमौ स्वमुखमेव पश्यति पश्यति तत् मुखं स्वीकर्तुम् इच्छति, परन्तु तन्मुखं न आगच्छति। सः यथा क्रीडनकम् इव तन्मुखं स्वीकुर्याम् इति इच्छति, परन्तु तन्मुखं न आगच्छति। तदा मातुः मुखं दृष्ट्वा एतत् मम कृते आवश्यकम्, एतेन मुखेन सह अहं क्रीडामि, एतत् स्वीकृत्य मम हस्ते ददातु इति सः रोदनं कर्तुम् आरभते। एवं रीत्या एतादृशाः याः लीला विशेषाः भगवता श्रीकृष्णेन कृताः वर्तन्ते, ते सर्वेपि श्रोतुम् अनुभवितुं च अत्यन्तम् आनन्ददायिकाः वर्तन्ते। यदा भगवान् श्रीकृष्णः पद्भ्यां सञ्चारं कर्तुम् आरभते तदा इतोपि विशेषाः लीलाः भगवान् दर्शितवान्। किं कृतवान् कृष्णः इत्युक्ते सर्वे वदन्ति नवनीतस्य अपहारं कृतवान्, नवनीतं भक्षितवान्। तत्र विवादः एव नास्ति, सर्वे एतत् आम् इति वदन्ति, सत्यम् एतत् कृतवान्। किमर्थम् एवं कृतवान्? किं तस्य बुभुक्षा आसीत् वा, तृषा आसीत् वा, क्षुधा आसीत् वा? किमर्थं सः कृष्णः एवं कृतवान्? सः परिपूर्णः अस्ति, तस्य जीवने न्यूनता एव नास्ति। क्षुधा वा, पिपासा वा, बुभुक्षा वा तस्य न भवत्येव। तथापि सः नवनीतस्य अपहारं कृतवान्, भक्षितवान्। किमर्थम् एवम् इति वयं यदि चिन्तयामः, का नीतिः अस्य? भगवान् अवतीर्णः मथुरायाम्, इदानीम् आगतः अस्ति गोकुले। किमर्थं मथुरापट्टणात् गोकुलं प्रत्यागतवान् इति एकवारं वयं चिन्तयामः, अस्य उत्तरं लभ्यते। एतावत् दूरं किमर्थम् आगतवान्? सः एतदर्थमेव आगतवान्, अत्र ये गोपालकाः सन्ति अहं तेषाम् अनुग्रहं करोमि इति धिया एव भगवान् अत्र आगतवान्। भगवतः एकः सङ्कल्पः अस्ति, यः कोऽपि भगवता अनुग्रहं प्राप्तुम् इच्छति सः भगवते किमपि सः समर्पयेत्। यत्किञ्चित् समर्पयति चेदेव भगवान् तत् स्वीकृत्य तस्य विषये अनुग्रहं करोति। उदाहरणार्थं वयं कुचेलं पश्यामः। कुचेलः कृष्णस्य अनुग्रहं प्राप्तुं द्वारकापट्टणं प्रति गच्छति। अत्यन्तं दरिद्रः, तस्य समीपे किमपि नास्ति,
कृष्णं प्रति अर्पयितुं तस्य समीपे किमस्ति? किमपि नास्ति। परन्तु कृष्णस्य सङ्कल्पः कः अस्ति? यस्यानुग्रहमिच्छामि तस्य वित्तं हराम्यहम्। यस्य अनुग्रहम् अहमिच्छामि तस्य सकाशात् अहं किमपि वाञ्छामि तस्य वित्तं हरामि। नाम तस्य समीपे अहं किमपि स्वीकरोमि, तस्य सकाशात् अहं किमपि स्वीकरोमि इति भगवतः इच्छा अस्ति। अतः एव दरिद्रः कुचेलः, तस्य समीपे किमपि नास्ति, तथापि तस्य सकाशात् पृथुकान् स्वीकृतवान्। पृथुकान् स्वीकृत्य भक्षितवान्, तदनन्तरमेव अनुग्रहं कृतवान्। तर्हि अत्र गोपालकाः एतेषाम् अनुग्रहः भवेत् इति भगवान् इच्छति। तर्हि तेषां सकाशात् सः किमपि वाञ्छति। गोपालकानां समीपे किं वा भवति? किमपि नास्ति। तेषां समीपे केवलं पयः अस्ति, क्षीरम् अस्ति, दधि अस्ति, नवनीतम् अस्ति, घृतम् अस्ति। केचन गोपालकाः, काश्चन गोप्यः अत्यन्तं लुब्धाः, ते किमपि दातुमपि न इच्छन्ति। अस्ति खलु इदानीं मम समीपे क्षीरमस्ति चेत् क्षीरं तु अर्पयितुं शक्यते, मम समीपे नवनीतमस्ति चेत् नवनीतं वा अर्पयितुं शक्यते। परन्तु ते सर्वेपि लोभिनः, लोभेन आविष्टाः, ते किमपि दातुमपि न इच्छन्ति। अतः भगवान् किं कृतवान् इत्युक्ते तेषां सकाशात् बलात् चौर्यं कृत्वा स्वीकृत्य तदनन्तरम् अनुग्रहं कृतवान्। तर्हि किमर्थं सः स्वीकृतवान् इत्युक्ते स्वस्य कृते नवनीतम् आवश्यकम् इति कारणेन सः न स्वीकृतवान्, परन्तु अनुग्रहं कर्तुम् एव भगवान् तत् स्वीकृतवान् अस्ति। एवं सः स्वमित्रैः सह बलरामेण च सह गत्वा सर्वत्र सञ्चारं कृत्वा कृत्वा सर्वेषां गृहं प्रविश्य तत्रत्यं नवनीतं दधि क्षीरं सः चोरयति स्म। कदाचित् सर्वाः अपि गोप्यः यशोदायाः समीपम् आगच्छन्ति। आगत्य कृष्णस्य विषये वदन्ति, भवत्याः पुत्रः एवं करोति, एवं करोति, एवं करोति। किं करोति? वत्सान् मुञ्चन् क्वचिदसमयान् क्रोशसञ्जातहासः एयं स्वाद्वत्यथ दधिपयः कल्पितैस्तेययोगैः मर्कं भोक्षन् विभजति स चेन्नास्ति भाण्डं भिनत्ति द्रव्यालाभे सुभृशकुपितो यात्युपक्रोशोकान्। सर्वे म्यूट् कुर्वन्तु। किं करोति इत्युक्ते सः कदाचित् एते यदि न यच्छन्ति तदा भगवान् वत्सान् मुञ्चति। नाम धेनोः वत्साः भवन्ति खलु, धेनोः वत्सान् मुञ्चति। भवान् गच्छतु, गत्वा गोः क्षीरं पिबतु इति मुञ्चति। ताः सर्वापि आगत्य वदन्ति, भोः किमर्थम् एवं करोति? असमये यदा दोहनं कर्तव्यं तदा वत्सः मोक्तव्यः, भवान् तु इदानीमेव मुञ्चति, तेन अस्माकं हानिः भवति खलु। तदा कृष्णः वदति, ये बद्धाः वर्तन्ते बद्धानां मोचनम् इति मम स्वभावः अस्ति। ये बद्धाः वर्तन्ते बद्धानां मोचनं कर्तव्यम् इति कारणेनैव अहम् अवतीर्णः अस्मि। यथा वयं सर्वे संसारे बद्धाः, संसारे बद्धान् अस्मान् कः मोचयति? कृष्णः एव खलु मोचयति। अतः बद्धानां मोचनम् अयं मम स्वभावः। ते बद्धाः जीवाः वा भवन्तु, मनुष्याः वा भवन्तु, अथवा गोवत्साः वा भवन्तु, परन्तु तेषां सर्वेषां मोचनं मम कर्तव्यमस्ति इति हसन् इति वदन् श्रीकृष्णः तत्र गोः वत्सान् मोचयति स्म। अपि च ये उपायाः चौर्यं कर्तुं ये उपायाः आवश्यकाः तान् सर्वानपि उपायान् सः करोति स्म।
तत्र द्वितीये श्लोके अन्तिमे श्लोके अस्ति हस्ताग्राह्ये रचयति विधिम्। यदि किञ्चित् उपरि उपरि अस्ति, हस्तेन ग्राह्यं नास्ति, हस्त अग्राह्यमस्ति, तदा किं करोति सः इत्युक्ते तत् स्वीकर्तुं बहून् उपायान् करोति। कदाचित् पीठम् आनयति, तत्र स्थापयति, कदाचित् उलूकलम् आनयति, तदा तस्य अधः स्थापयति, उलूकलम् आरुह्य तत् स्वीकरोति। कदाचित् एवमपि करोति स्म, ये कृष्णं वारयितुं कृष्णं दण्डयितुम् आगच्छन्ति खलु, गोपालकाः वा तेषां पत्न्यः वा स्त्रियः वा यदि आगच्छन्ति, तदा सः किं करोति, बहु उपरि अस्ति चेत् उलूखलम् आरुह्य तदनन्तरं ये आगताः तेषां कण्ठम् आरुह्य पुनः स्वीकरोति स्म, तेषामेव कण्ठम् आरुह्य पुनः स्वीकरोति स्म। एतादृशान् बहून् उपायान् सः करोति। कदाचित् मर्कं भोक्ष्यन् केवलं सः एव न भक्षयति, मर्कटानां कृते ददाति, मार्जालानां कृते सः ददाति, शुनकानां कृते सः ददाति। किमर्थमेवम् इत्युक्ते भगवान् अस्मान् सूचयति, भगवतः तृप्तिः केवलं मनुष्याणां भोजनेन न भवति, सकलविधानां प्राणिनाम् आहारदानेन भगवान् तृप्तः भवति। अतः एव अस्माकं व्यवहारे यथा अतिथिपूजनम् इत्यस्ति, अहं ह्यः अतिथिपूजनस्य विषये उक्तवान्। अतिथिपूजनं केवलम् अस्माकं दायित्वं नास्ति, तेन सह बलिहरणम् इति कुर्वन्ति। बलिहरणं नाम अस्माकं भोजनात् पूर्वं गृहात् बहिः गत्वा तत्र अन्नं स्थापनीयम्। यजमानः स्वस्य भोजनात् पूर्वं गृहात् बहिः गत्वा तत्र सः किञ्चित् अन्नं स्थापयति। एतत् बलिहरणम् इति वदन्ति। बलिहरणं किमर्थम् इत्युक्ते केवलं मनुष्यस्य भोजनेन कृष्णः न तृप्यति, परन्तु सकलविधानां पशुपक्षिप्राणिनां भोजनेन केवलं भगवान् तृप्तः भवति। एतत् सूचयितुं भगवान् मर्कटानां कृते ददाति, मार्जालानां कृते ददाति, तत् सर्वं स्वीकृत्य ददाति। यदि किमपि न ददाति इति चिन्तयामः, तर्हि भगवान् किं करोति इत्युक्ते तत् भाण्डमेव स्वीकृत्य तत्र भाण्डं विभज्य पुनः गच्छति। एवं कापि गोपिका स्त्री एवमपि कृतवती। किं कृतवती इत्युक्ते सर्वं गृहम् अन्धकारपूर्णं कृतवती, अन्धकारमयं कृतवती। किमर्थमेवं? यदि कृष्णः मम गृहं प्रविशति, नवनीतं कुत्र अस्ति, क्षीरं कुत्र अस्ति, दधि कुत्र अस्ति, सः न जानीयात्। ये अत्र अस्ति इति जानाति चेदेव खलु हस्तं तत्र संस्थाप्य तत् स्वीकरोति। अतः तत् तस्य दृष्टिगोचरं न भवेत् इति कारणेन किं कृतवान्, सर्वं गृहं सा किं कृतवती, सर्वं गृहम् अन्धकारपूर्णं कृतवती। कृष्णः तत्रापि आगच्छति, सा वदति ध्वान्तागारे, ध्वान्तः नाम अन्धकारः, ध्वान्तागारे धृतमणिगणं स्वाङ्गमर्थप्रदीपं काले गोप्यो यरिहि गृहकृत्येषु सुव्यग्रचित्ताः। यदि एतादृश्यः गोप्यः तत्र अन्धकारं कृतवत्यः, तथापि सः तत्र तेजः सृजति, प्रकाशं सृजति। कस्मात् सृजति? तस्य कण्ठे एकः मणिः अपि न भवति, तथापि सः तत्र प्रकाशं सृजति। कथम् इत्युक्ते सा न जानाति अस्य देहः अयं स्वप्रकाशः अस्ति। भगवान् श्रीकृष्णः स्वप्रकाशः, सः ज्ञानानन्दपूर्णः अस्ति। तस्य देहः
यथा अस्माकं देहः मांसेन रुधिरेण अस्थिना च पूर्णः अस्ति तथा तस्य देहः नास्ति, सः चिदानन्दघनः अस्ति। तस्य देहः एव तेजोमयः अस्ति। तेजोमयेन देहेन यदा गच्छति समग्रः अपि प्रदेशः प्रकाशमयः भवति। तेन प्रकाशेन प्रकाशं सृष्ट्वा सः तत्रत्यं पदार्थं स्वीकरोति इति तस्य तत्र विशेषतः विवरणं दत्तमस्ति। एका तावत् वदति, भवत्याः पुत्रः अस्माभिः सह बहु विवादं करोति, कलहं करोति, वाग्वादं करोति। काचित् गोपिका स्त्री किं कृतवती इत्युक्ते, कृष्णः यदा आगच्छति तदा द्वारस्य पृष्ठभागे सा तिष्ठति। कृष्णः साक्षात् प्रविष्टवान्, नवनीतभाण्डं स्वीकृतवान्, तत्र हस्तं स्थापितवान्। एषा पूर्वमेव चिन्तितवती, अहं तावत् एतत् रेड् हैण्डेड् इति वदन्ति खलु, तद्वत् अस्य बन्धनं मया कर्तव्यम् इति सा चिन्तितवती। इति कारणेन सा तत्र गत्वा हस्तं गृहीतवती, कृष्णस्य हस्तं गृहीतवती, पृष्टवती, हस्तः किं नवनीतभाजनमुखे न्यस्तस्त्वया श्रीपते। सा पृच्छति, मम गृहं किमर्थं भवान् प्रविष्टवान्? अस्तु प्रविष्टवान् इति चिन्तयामः, आगत्य मम नवनीतभाण्डे किमर्थं हस्तं स्थापितवान् वदतु इति पृच्छति। तदा कृष्णः उक्तवान्, मम नवनीतस्य आवश्यकता अस्ति इति कारणेन अहम् अत्र नागतवान्, परन्तु बहोः कालात् नवनीतमेव मां प्रार्थयते स्म। किमिति? कृष्ण अत्र आगत्य माम् इतः नयतु, अस्मात् गृहात् मां नयतु इति स्वयं नवनीतमेव मां प्रार्थयते स्म, अतः आगतवान्। तदा सा गोपी पृष्टवती, भो किमर्थं नवनीतं प्रार्थयते? अत्र कः क्लेशः अस्ति नवनीतस्य? अत्र मम गृहे स्थातुं नवनीतस्य यदि क्लेशः अस्ति तर्हि खलु नवनीतम् आगत्य माम् इतः नयतु इति पृच्छति। कः क्लेशः अस्ति नवनीतस्य? सः कृष्णः वदति, पूर्वं नवनीतं मां प्रति अवदत्। किम् अवदत् इत्युक्ते, एषा अत्यन्तं कठोरा अस्ति गोपी, एतस्याः गृहे कोमलः अहम् अत्र स्थातुं न शक्नोमि, अतः कृष्ण इतः मां नयतु, भवतः उदरे स्थापयतु इति। किमर्थम् इत्युक्ते भवतः उदरम् अत्यन्तं सुकोमलमस्ति इति कारणेन कोमलः अहं कोमले स्थले एव स्थातुं शक्नोमि, अस्याः गृहे स्थातुं न शक्नोमि इति नवनीतं मां प्रार्थयति इति कारणेन अहम् अत्र आगतवान्। सा गोपी तावता न त्यक्तवती, पुनः पृष्टवती, भोः भवान् भवतः विषये वदति, अहं कोमलः अस्मि, अहं सुकुमारः अस्मि, कथं भवान् कोमलः भवति? किमर्थमित्युक्ते यस्य श्रीचरणाम्बुजेन शकटः सञ्चूर्णिताङ्गोऽभवत्। भवतः पादस्पर्शेन खलु शकटासुरः मृतः, तर्हि भवतः पादौ कथं कोमलौ भवतः? भवान् कठोरः अस्ति, भवान् कठोरः अस्ति इति कारणेन एव भवान् तादृशं राक्षसं मारितवान्, नो चेत् कथं भवान् कोमलः भवितुमर्हति? तदापि श्रीकृष्णः उक्तवान्, सत्यमुक्तं भवत्या, मम सर्वेपि अवयवाः कोमलाः वर्तन्ते, सुकुमाराः वर्तन्ते, केवलं पादः कठोरः अस्ति। पादः अपि कठोरः किमर्थं जातः इत्युक्ते भवत्याः कारणेन इति वदति। अरे सर्वं मम शिरसि स्थापयति, अहं किं कृतवान्, अहं किं कृतवती? भवत्याः पादः मम कारणेन किमर्थं कठोरः जायते?
सः उक्तवान् यदा अहं शिशुः आसम् तदा भवती किं कृतवती मां भवत्याः वक्षस्थले संस्थाप्य मां क्रीडितवती खलु अतः भवत्याः वक्षस्थलम् अत्यन्तं कठोरमस्ति तादृशस्य कठोरस्य वक्षस्थलस्य सम्पर्केण मम पादौ कठोरौ जातौ अतः केवलं पादयोः एव काठिन्यमस्ति अन्यत्र सर्वत्र कुत्रापि काठिन्यं नास्ति इति वादं कृत्वा मूकताभावं सम्प्राप्य भगवान् ततः नवनीतादिकं नयति इति ताः सर्वाः अपि गोप्यः आगत्य यशोदायाः समीपे कृष्णस्य विषये उक्तवत्यः तदा यशोदा उक्तवती तर्हि एवं कुर्वन्तु यदि भवतीनां गृहं प्रति कृष्णः आगच्छति तर्हि तं भवतीनां गृहे स्तम्भः अस्ति खलु स्तम्भे स्तं बन्धयन्तु सम्यक् दण्डेन तं ताडयन्तु किमर्थं भवत्यः ताडयन्ति इति अहं न पृच्छामि भवत्यः सर्वेपि आगत्य सः एवं कृतवान् सः एतत् चोरितवान् इति कथनस्य अपेक्षया यदि भवतीनां गृहं प्रति सः कृष्णः आगच्छति तर्हि भवतीनां गृहे स्तम्भः अस्ति खलु स्तम्भे स्तं बद्ध्वा दण्डेन सम्यक् तं ताडयन्तु इति वदन्ति तथा ताः गोप्यः उक्तवत्यः एतादृशः उपायः अस्माभिः पूर्वमेव कृतः अस्ति किमर्थमित्युक्ते तं नीत्वा यदि वयम् उलूखले बन्धयामः तर्हि सः कृष्णः किं करोति उलूखलमेव नयति भवत्याः वचनं श्रुत्वा यदि स्तम्भे वयं बन्धयामः तं सः यदि स्तम्भमेव नयति गृहं पतति चेत् कः दायित्वं स्वीकरोति गृहस्य विषये अतः भवत्याः पुत्रः एतादृशं चौर्यादिकं करोति इति एवं रीत्या ताः सर्वाः अपि आगत्य तत्र कृष्णस्य विषये बहु उक्तवत्यः इति वयं जानीमः अनन्तरं यदि कृष्णस्य विषये वक्तव्यमस्ति तत्र यशोदायाः अपि माहात्म्यं वर्तते तस्याः अपि श्रेष्ठत्वमस्ति किमर्थमित्युक्ते सा कृष्णं नीत्वा कृष्णस्य स्नानं कारितवती भाग्यं खलु एतत् कस्याः वा स्त्रियः एतादृशं भाग्यं लभ्यते यद्रोमरन्ध्रपरिपूर्तिविधावदक्षाः वाराः जन्मनि बभूवुरमी समुद्राः यदा अयमेव पूर्वावतारे वराहः आसीत् वराहस्य एकैकरोमकूपे एकैकः समुद्रः अस्ति तादृशः वराहरूपेण अवतीर्णः श्रीकृष्णः यदि इदानीं सः बालकरूपेण तिष्ठति तादृशं बालकं यशोदा माता स्नापयति तर्हि किं वा भाग्यं तस्याः इति वक्तुं शक्यते तदनन्तरं यथा बालकाः कुर्वन्ति खलु क्षीरं कदाचित् न पिबन्ति हठं प्रदर्शयन्ति एतत् सर्वं वयं जानीमः तदा कदाचित् माता यशोदा एवं कृष्णः अनयोः मध्ये कश्चन संवादः एवं जातः इति कविः वर्णयति सः कृष्णः मातः इति मातरं सम्बोधयति मातः इति सम्बोधयति तदा यशोदा वदति किं यदुनाथ किं कर्तव्यं देहि चषकं चषकं देहि इति पृच्छति कृष्णः किं तेन पातुं पयः पयः पातुम् इच्छामि
अतः मम कृते चषकम् आवश्यकं, चषकं देहि इति कृष्णः मातरं प्रति पृच्छति। तदा यशोदा वदति, इदानीं क्षीरं नास्ति, क्षीरं सर्वं समाप्तमस्ति, इदानीं क्षीरं नास्ति, अतः तर्हि कदा ददाति? सा उक्तवती, इदानीं मध्याह्नकालः खलु, इदानीं क्षीरं न भवति, सायङ्काले पुनः दोहनं भवति, दोहनेन क्षीरं लभ्यते, अतः अहं रात्रौ ददामि, निशायां ददामि इति सा उक्तवती। तर्हि कृष्णः पृच्छति, रात्रिः नाम का? रात्रिः नाम कीदृशी भवति इति पृच्छति। रात्रिसमयः इत्युक्ते कः समयः सः? सः न जानाति रात्रिः नाम कः भवति। तदा यशोदा वदति, रात्रिः नाम यदा अन्धकारः भवति खलु सर्वत्र, सः समयः रात्रिः इति वदन्ति। तर्हि सः कृष्णः किं कृतवान्? इदानीं तस्य कृते तावत् क्षीरपानं कर्तव्यमेव अस्ति। अतः सः किं कृतवान् इत्युक्ते, स्वस्य चक्षुषि निमील्य, इदानीम् अन्धकारः जातः अस्ति, अतः चषकं देहि, अहं पयः पिबामि इति उक्तवान्। एवं कृष्ण यशोदयोः विशिष्टः कश्चन संवादः वर्तते। अनन्तरं कदाचित् सर्वेपि बालकाः क्रीडितुं गताः। सामान्यतया सर्वेषां बाल्ये अपि सर्वे एतत् कृतवन्तः। किमित्युक्ते मृत्तिकायाः भक्षणं प्रायः सर्वेपि कृतवन्तः। प्रायः अहमपि कृतवान्, भवन्तः सर्वेपि प्रायः कृतवन्तः इति अहं मन्ये। परन्तु यदि अस्माकं पुत्राः बालकाः यदि मृत्तिकां भक्षयन्ति, तदा अस्माकं क्रोधः भवति। एवमेव श्रीकृष्णः अपि कदाचित् क्रीडनार्थं गतवान् गोपैः सह। बलरामः अपि तत्र आसीत्। सर्वे कृष्णः तत्र यमुनानद्याः तीरे मृत्तिकां भक्षितवान्, मृदं भक्षितवान्। तत्र यः ज्येष्ठः वर्तते खलु, ज्येष्ठः भ्राता, तस्य एतदेव कार्यं भवति। कनिष्ठः यद्यत् करोति तत्सर्वम् आगत्य मातुः सकाशे वक्तव्यम्। एवमेव बलरामः अपि एवमेव कृतवान्। आगत्य मात्रे न्यवेदयत्, कृष्णो मृदं भक्षितवान् इति मात्रे न्यवेदयन् आगत्य मातुः समीपे उक्तवती। सा यशोदा कृष्णं हस्ते गृहीत्वा उक्तवती, किं मृदं भक्षितवान्? कृष्णः उक्तवान्, नाहं भक्षितवान् अम्ब, सर्वे मिथ्याभिशंसिनः। अहं मृदं न भक्षितवान् एव इति उक्तवान्। परन्तु अस्तु, किञ्चित् सः किमर्थं भक्षितवान् इत्युक्ते, अग्रे ब्रह्माण्डस्य प्रदर्शनं कर्तव्यमस्ति। ब्रह्माण्डस्य प्रदर्शनं केवलम् एवं यथा ऐन्द्रजालिकः, जादूगर् इति वदन्ति खलु, ऐन्द्रजालिकः पुरुषः वस्तूनि प्रदर्शयति मायया, तद्वत् कृष्णः न प्रदर्शयति। सः सर्वं सृष्ट्वा प्रदर्शयति। तर्हि सृष्टिः कर्तव्या चेत् तस्य उपादानकारणम् आवश्यकम्। अतः पूर्वमेव ब्रह्माण्डस्य कृते यत् उपादानकारणमस्ति मृत्तिका, तां मृत्तिकां भक्षितवान्। तदनन्तरं सः ब्रह्माण्डं प्रदर्शयति, तदर्थं सः मृत्तिकां भक्षितवान्। परन्तु यदि माता पृच्छति, सः वदति, नाहं भक्षितवान् अम्बा, अहं न भक्षितवान् एव इति वदति। अत्र कश्चन व्याख्यानकारः एवं तत्र स्वीकरोति, अरे भगवान् कृष्णः एतत् न जानाति वा? नानृतात् पातकं परम्, असत्यवचनस्य अपेक्षया अन्यत् पापमेव न भवति। तर्हि किमर्थं भगवान् श्रीकृष्णः अनृतं वदति? तर्हि सामान्यः कश्चन मनुष्यः असत्यं वदति चेत् चिन्ता नास्ति। अयं तावत् लोकशिक्षणार्थम् आगतवान् अस्ति। यदि लोकशिक्षणार्थम् आगतवान् सः एव असत्यं वदति, तं दृष्ट्वा सर्वे किं कुर्वन्ति? असत्यमेव वदन्ति खलु। यथा राजा तथा प्रजाः।
अयमेव यदि असत्यं वदति सर्वेपि असत्यं वदन्ति। तर्हि किमर्थम् असत्यम् उक्तवान्? अतः व्याख्याकारः किं करोति इत्युक्ते सः असत्यं न उक्तवान् एव, सः सत्यमेव उक्तवान्, परन्तु सा विपरीततया ज्ञातवती तावदेव। यशोदा विपरीततया ज्ञातवती, परन्तु कृष्णः सत्यमेव उक्तवान्। तत्र नाहं भक्षितवान् अम्बा इत्यस्ति खलु, अहम् अम्बा इति सम्बोधनम्, अम्बा अहं न भक्षितवान् इति एवम् अन्वयः कर्तुं शक्यते। अहं न भक्षितवान्, अहं न भक्षितवान्, परन्तु नाहम् इति अस्ति। अत्र एवमपि पदविभागः कर्तुं शक्यते, न अहम् इत्यपि कर्तुं शक्यते, ना अहम् इत्यपि कर्तुं शक्यते। सवर्णदीर्घसन्धिः उभयतापि भवति। न अहम् इति अस्ति चेदपि नाहम् इति भवति, ना अहम् इत्यस्ति चेदपि नाहम् इति भवति। तर्हि इदानीं कथं पदविभागः अस्माभिः कर्तव्यः? ना अहं भक्षितवान्, ना इति यदा दीर्घः भवति तदा निषेधः इत्यर्थः न भवति। तर्हि ना इत्यस्य अर्थः परमपुरुषः, अर्थः परमपुरुषः अहं भक्षितवान्। तर्हि सर्वे मिथ्याभिशंसिनः, सर्वे मिथ्या वदन्ति इति कथम् इदानीं युक्तं भवति? अतः तत्र किं कर्तव्यम् इत्युक्ते सर्वे अमिथ्याभिशंसिनः इति पदच्छेदः कर्तव्यः। सर्वे अमिथ्याभिशंसिनः, सर्वे अमिथ्या वदन्ति नाम सत्यमेव वदन्ति इति एवं रीत्या व्याख्यानं कर्तुं शक्यते। यदि सत्यगिरस्तर्हि समक्षं पश्य मे मुखम्, एवं रीत्या मम मुखं पश्यतु इति उक्त्वा मुखं सः उद्घाटयति इति वर्तते। भवतु इदानीं व्यादेहि इति यदा सा वदति, मुखम् उद्घाटय इति यदा वदति, मुखम् उद्घाटितवान्, परन्तु तत्र सः किं दर्शितवान्? ब्रह्माण्डं दर्शितवान्, न पुनः मृत्तिकाम्। किमर्थम् एवं कृतवान् इत्युक्ते तत्र पञ्चीकरणप्रक्रिया, ये वेदान्तं जानन्ति ते पञ्चीकरणप्रक्रियां जानन्ति। मृत्तिकायाम् अपि पृथिवीभागः अस्ति, तत्रापि अन्येषां भूतानां भागाः अपि तत्र भवन्ति इति सर्वेपि जानन्ति। ये वेदान्तस्य अध्ययनं किञ्चिदिव कुर्वन्ति ते सर्वेपि जानन्ति पञ्चीकरणप्रक्रियया जगतः सृष्टिः जाता अस्ति। तर्हि मृत्तिकायामपि तेजोभागः अस्ति, मृत्तिकायामपि जलभागः अस्ति, मृत्तिकायामपि आकाशभागः अस्ति। एतत् सर्वमपि अस्माभिः ज्ञातव्यं। पञ्चीकरणप्रक्रियया एव जगतः सृष्टिः जाता अस्ति इति बोधयितुं भगवान् यदा मुखम् उद्घाटयति तस्मिन् मुखे सः ब्रह्माण्डं दर्शयति। सा तत्र ददृशे विश्वं जगत्स्नास्तु च खं दिशः, खं नाम आकाशं, दिशः साद्रिद्वीपाब्धिभूगोपलं सवायुवग्नीन्दुतारकं ज्योतिश्चक्रं जलं तेजः नभः स्वर्व्यदेव च वैकारिकाणीन्द्रियाणि मनोमात्रा गुणस्त्रयः एतद्विचित्रम्, एतत् सर्वं विचित्रं जगत् सः स्वमुखे दर्शितवान्। अत्र केचन कुचोद्यं कुर्वन्ति। कुचोद्यं नाम विचित्रं प्रश्नं कुर्वन्ति। कृष्णः स्वमातुः कृते ब्रह्माण्डं दर्शितवान् खलु, मुखे यदि ब्रह्माण्डं दर्शितवान् तस्मिन् ब्रह्माण्डे यशोदा अपि आसीत्, तस्मिन् ब्रह्माण्डे यशोदां दर्शितवान् वा इति केचन कुयुक्तिं प्रदर्शयन्ति। ब्रह्माण्डः दृष्टः चेत् तस्मिन् ब्रह्माण्डे यशोदा अपि अस्ति, तर्हि यशोदां दर्शितवान् वा यशोदायाः कृते? परन्तु एतत् सत्यम्, एतत् विश्वसनीयं च अस्ति। भगवान् स्वमुखे ब्रह्माण्डं दर्शितवान्, तस्मिन् ब्रह्माण्डे गोकुलं दर्शितवान्, गोकुले नन्दगोपस्य गृहं दर्शितवान्, तस्मिन् गृहे
यशोदा कृष्णस्य मुखे किमपि पश्यन्ती अस्ति इत्यपि दर्शितवान्। एतदस्ति भगवतः श्रीकृष्णस्य सामर्थ्यं। कुत्रापि अस्माकं कुचोद्यस्य अस्माकम् आक्षेपस्य अवकाशं भगवान् कृष्णः न ददाति। कदाचित् यशोदा दधि मथनं कुर्वती आसीत्। कृष्णस्य वैशिष्ट्यमित्युक्ते लीलाशुकः। कृपया वदामि, लीलाशुकं पठन्तु। कृष्णकरुणामृतं भवन्तः सर्वेपि एकवारं पठन्तु। अस्माकं बालकाः कथम् उत्तिष्ठन्ति शयनात् इति वयं जानीमः। वयम् अत्र अलाराम् स्थापयामः, तथापि न उत्तिष्ठन्ति। किमपि शब्दं कुर्मः, न उत्तिष्ठन्ति। मुखे जलं क्षिपामः, तथापि न उत्तिष्ठन्ति। परन्तु कृष्णः कथं तस्य उत्थानं भवति स्म, निद्रायाः उत्थानं कथं भवति स्म। नाम गोकुलं खलु, सर्वेषु गृहेष्वपि दधिमथनं क्रियते स्म। तस्य प्रभातः प्रभातकालः कथं भवति स्म इत्युक्ते दधिमथननिनादैः त्यक्तनिद्रप्रभाते। दधिमथन इति खलु, तेन शब्देन सः उत्तिष्ठति स्म इति वदन्ति। तथा यशोदा अपि दधिमथनं करोति स्म। अयं गत्वा तस्याः अङ्के पुनः सुप्तवान्। सा तत्रैव तस्य कृते क्षीरमपि ददाति, स्तन्यपानमपि सः तदा तत्र कारयति। एवं यदा कुर्वती आसीत्, मथनं कुर्वती आसीत्, चुल्याः उपरि क्षीरमपि स्थापितवती। वयं सर्वे जानीमः, प्रातःकाले महिलाः बहूनि कार्याणि एकदा एव कुर्वन्ति। कुत्रचित् कुक्कर् स्थापयन्ति, कुत्रचित् अन्यत् कार्यं कुर्वन्ति, कुत्रचित् वाशिङ्ग् मिशन् चलति। एवं रीत्या एकदा एव बहु टास्क्स् ते कुर्वन्ति, बहूनि कार्याणि कुर्वन्ति। एवमेव यशोदा अत्र दधिमथनं कुर्वती अस्ति। तेन सह इदानीमेव उत्थाय आगतवान् कृष्णः, तस्य कृते क्षीरपानमपि कुर्वती अस्ति। चुल्याः उपरि क्षीरमपि उष्णं कर्तुं, क्षीरम् उष्णं कर्तुं चुल्याः उपरि क्षीरमपि स्थापितम्। इदानीं तत्र अग्निः अधिकः जातः इति पात्रात् बहिः क्षीरं पतति। इदानीं सा किं कृतवती? कृष्णं तत्रैव संस्थाप्य, भूमौ संस्थाप्य, तत्र गत्वा क्षीरम् अधः स्थापितम्। कृष्णः क्रुद्धः जातः। मम अपेक्षया भवत्याः कृते क्षीरम् अधिकं जातं वा इति तस्य मनसि आगतम्। तदा सः किं कृतवान् इत्युक्ते, सञ्जातकोपः सन्दश्य दद्भिः आसीत्। तत् पाषाणं क्षिप्त्वा तत् भाण्डं भग्नं कृतवान्। तदा मातुः यशोदायाः कृते अत्यन्तं कोपः आगतः। एकं रज्जुम् आनीतवती। रज्जुं स्वीकृत्य तस्याः कृष्णस्य कृते बन्धनं कृतवती। परन्तु यदा बन्धनं कृतवती, तदनन्तरम् उलूखले बन्धयितुं सा आरभते। परन्तु रज्जुः तदपि द्व्यङ्गुलं न्यूनम्, अङ्गुलं द्व्यङ्गुलं नूनं भवति। कियत् पुनः अन्यं रज्जुम् आनय्य तत्र पुनः बन्धयित्वा जायिण्ट् कृत्वा पुनः बन्धनार्थं प्रवृत्ता भवति, पुनः द्व्यङ्गुलं नूनं भवति। किमर्थम् एवं भवति इत्युक्ते, कृष्णं बन्धयितुं रज्जुः अस्माकं समीपे भवेत्, सः रज्जुः त्र्यङ्गुलः भवेत्। ज्ञानं, भक्तिः, वैराग्यम् इति त्र्यङ्गुला रज्जुः अस्ति चेत्, तया एव रज्जुवा वयं कृष्णं बन्धयितुं समर्थाः भवेम। इदानीं तावत् यशोदायाः कृते एक अङ्गुलात्मकं रज्जुः, एक अङ्गुलात्मकः रज्जुः अस्ति। तत् किं
भक्तिः भक्तिः नाम प्रेम स्नेहः कृष्णे प्रेम अस्ति परन्तु ज्ञानं नास्ति मम पुत्रः एव भगवान् इति ज्ञानं नास्ति वैराग्यं तु नास्त्येव तर्हि ज्ञानं नास्ति वैराग्यं नास्ति एतादृशेन रज्ज्वा अहं बद्धः न भवामि तथापि तस्याः महान्तं प्रयत्नं दृष्ट्वा भगवान् तस्याः वशं गतः अभवत् भवतु ज्ञानम् इति रज्जुः नास्ति वैराग्यम् इति रज्जुः नास्ति यदपि भक्तिः अस्ति खलु भक्तिः मम कृते पर्याप्ता इति कृत्वा भगवान् बद्धः अभवत् उलूखले तं बन्धयति यशोदा कृष्णः तम उलूखलं बहिः गृहात् बहिः नयति गृहात् बहिः उद्याने द्वौ वृक्षौ आस्तां सः उलूखलं तत्र नयति तदा तयोः वृक्षयोः पतनं जातं ताभ्यां वृक्षाभ्यां द्वौ यक्षौ आगतवन्तौ तयोः कृते नारदस्य शापः आसीत् कदाचित् एतौ यक्षौ तत्र स्नानं कुर्वन्तौ आस्ता तदपि नग्नौ भूत्वा तस्मिन् सन्दर्भे नारदः आगतवान् नारदः आगतवांश्चेदपि एतौ उत्थाय वस्त्रं न धरन्ति अहङ्कारेण वर्तेते इति कारणेन नारदः तौ अशपत् भवन्तौ वृक्षौ भवताम् इति सः शपति तेन कारणेन इमौ वृक्षौ भूत्वा इदानीं कृष्णस्य गृहस्य पुरतः आस्ताम् परन्तु तदा एव तौ नारदं प्रार्थितवन्तौ कदा वा अस्माकं शापान् मोक्षः भवति तदा नारदः वदति कृष्णस्य स्पर्शेन भवतोः मोक्षः भवति मोचनं भवति वृक्ष जन्मनः सकाशात् मोक्षः भवति इति कृष्णः पूर्वमेव उक्तवान् आसीत् नारदः पूर्वमेव उक्तवान् आसीत् तदा तदनुगुणम् इदानीं तयोः मोचनं जायते तस्मिन् सन्दर्भे तौ यक्षौ एवं प्रार्थनां कुरुतः कृष्ण कृष्ण महायोगिन् त्वामाद्यः पुरुषः परः व्यक्ताव्यक्तमिदं विश्वम् रूपं ते ब्रह्मणा विदुः स भवान् सर्वलोकस्य भवाय विभवाय च अवतीर्णोऽसि भागेन साम्प्रतं पतिराशिषाम् किमर्थं भगवतः अवतारः इत्युक्ते सर्वलोकस्य भवाय विभवाय च भव शब्दस्य अर्थः मङ्गलं सर्वस्य लोकस्य मङ्गलं भवेत् इति कारणेन भगवान् अवतीर्णः भवति विभवाय विभवं नाम ऐश्वर्यं ये कृष्णस्य कथाः चिन्तयन्ति ये कृष्णस्य कथाः शृण्वन्ति ये कृष्णस्य कथाः निरन्तरं गायन्ति तेषां कृते धनं ददामि ऐश्वर्यं ददामि इति ज्ञापयितुं भगवान् अत्र भूमौ अवतीर्णः भवति तदनन्तरं तौ एवं प्रार्थयतः वाणी गुणानुकथने श्रवणौ कथायां हस्तौ च कर्मसु मनस्तव पादयोर्नः स्मृत्यां शिरस्तव सुरप्रवर प्रणामे दृष्टिः सतां दर्शनेस्तु भवत्तनूनाम् इयं प्रार्थना अस्माकं जीवने निरन्तरं भवेत् भगवान् अस्माकं कृते बहु दत्तवान् इत्यस्य अर्थः सः अस्माकं कृते विद्यां दत्तवान् गृहं दत्तवान् कुटुम्बं दत्तवान् मित्राणि दत्तवान् सर्वेषाम् अपेक्षया जीवने शान्तिं दत्तवान् इतोपि अग्रे गत्वा किं दत्तवान् इत्युक्ते कृष्णः अस्माकं कृते भगवान् इमं मनुष्यदेहं दत्तवान् अस्ति
अयं हि परमो लाभः। मनुष्यदेहस्य प्राप्तिः इत्युक्ते महान् लाभः अस्ति। तर्हि भगवान् यद्यत् दत्तवान् तत्सर्वं तस्य कृते अस्माकं कृते अन्नं ददाति, तदा वयं किञ्चिदिव भगवतः कृते नैवेद्यम् अर्पयामः। यदि भगवान् अस्माकं कृते इवं मनुष्यशरीरं मनुष्यदेहं दत्तवान् चेत् तर्हि एतदपि भगवतः कृते अर्पणं भवेत् खलु। तर्हि कथं देहस्य अर्पणं कथं कर्तुं शक्यते? इदानीं फलं चेत् कस्मिंश्चन पात्रे वा कस्याञ्चन स्थालिकायां वा संस्थाप्य फलानाम् अर्पणं कर्तुं शक्नुमः, अथवा अन्नस्य अर्पणं कर्तुं शक्नुमः। शरीरस्य अर्पणं कथं कर्तुं शक्यते? शरीरे यानि इन्द्रियाणि वर्तन्ते तानि इन्द्रियाणि भगवतः पूजायां यदि उपयुञ्जुमहे तर्हि देहस्य अर्पणं भगवतः कृते भवति। अतः एव वदन्ति वाणी गुणानुकथने। अस्माकं वाणी अस्ति। लोके बहवः प्राणिनः सन्ति ये वक्तुं न समर्थाः। महान् क्लेशः अन्तः अनुभूयते, परन्तु वक्तुं ते समर्थाः न सन्ति। मूकप्राणिनः बहवः सन्ति, परन्तु अस्माकं सौभाग्यमस्ति, अस्माकं वाणी अस्ति, वक्तुं वयं शक्नुमः। मनुष्येष्वपि केचन सन्ति, मूकाः सन्ति, ते वक्तुं न शक्नुवन्ति। तदा ज्ञायते अरे कीदृशः अनुग्रहः मयि कृतः भगवता। किमर्थं? सः मम कृते वक्तुं सामर्थ्यं दत्तवान्। तर्हि अस्याः वाण्याः कथं भगवति अर्पणं कर्तव्यं? गुणानुकथने। सर्वदा भगवतः गुणानां कीर्तनम् अनया वाण्या भवति चेत्, अनया जिह्वया भवति चेत् तदेव वाण्याः भगवति अर्पणं नाम। स्तोत्रपारायणं, पद्यानां कथनं, भगवतः माहात्म्यस्य कथनम् अस्माकं जिह्वया क्रियते चेत् अलं तदेव समर्पणं भगवति। श्रवणौ कथायां भगवान् श्रवणेन्द्रियं दत्तवान् अस्ति। तर्हि श्रवणेन्द्रियस्य अर्पणं कथं कर्तव्यं? निरन्तरम् अन्येषां विषये श्रवणं। सः एवं कृतवान्, सः एवम् अन्यत्र गतवान् आसीत्, सः एवं धनम् अर्जितवान् अस्ति, एवं श्रोतुं वयं सर्वदा उत्सुकाः भवेम। परन्तु किञ्चित् तत् न्यूनीकृत्य इति भगवतः कथाश्रवणे अस्माकं श्रवणेन्द्रियस्य उपयोगं कुर्मः तर्हि श्रवणेन्द्रियमपि भगवति अर्पितं भवति। हस्तौ च कर्मसु भगवतः अभिषेकः, भगवतः पूजार्थं पुष्पाणाम् आहरणं, तुलस्याः आहरणं, एतैः कर्मभिः हस्तयोः अर्पणं कर्तुं वयं शक्नुमः। यदि एवं वदामः, सर्वे वदन्ति आचार्य यत्किञ्चिद्वा वदतु कुर्मः, परन्तु पूजादिकं कर्तुं समयः नास्ति। किमर्थं? प्रातः उत्थाय गन्तव्यमस्ति, कार्यालयं प्रति गन्तव्यं। तत्र एकं विषयं वदामि। अस्माकं भारते देशे बहवः चक्रवर्तिनः आसन्। चक्रवर्ती इत्युक्ते सः अखण्डस्य भूमण्डलस्य अधिपतिः भवति। वयं तावत् चक्रवर्तिनः न, राजानः अपि न, दासाः। यत्र कुत्रचित् कार्यालये वयं दासाः। तादृशेषु चक्रवर्तिषु अम्बरीषः इति एकः चक्रवर्ती आसीत्। अम्बरीषो महाराजः सप्तद्वीपवतीं महीं, सः सप्तद्वीपवतीं, सप्तसागरैः सप्तद्वीपैः उपेतां
महीं भूमिं सः पालयति स्म अम्बरीषः। सः प्रतिदिनं स्वराज्ये यानि भगवन्मन्दिराणि सन्ति तत्र गत्वा स्वयमेव तेषां मार्जनादिकं सः एव करोति स्म। स्वगृहे पूजादिकं केवलं न, तत् समाप्य मन्दिरेषु गत्वा मन्दिराणां मार्जनं सः एव करोति स्म। करौ हरेर्मन्दिरमार्जनादिषु इति वदन्ति। तर्हि यदि एकः चक्रवर्ती एव तथा करोति चेत् वयं कर्तुं न शक्नुमः। तर्हि इदानीम् अस्माकं जीवने अस्माकं हस्तयोः उपयोगः कः? भवतु किञ्चिदेव अस्माकं प्राचीनान् वयं पश्यामश्चेत् किमपि ते लिखन्ति स्म। रामनाम लेखनयज्ञः इति वा, राम राम इति वा, श्रीराम जय राम इति वा लिखन्ति स्म। तेन कारणेन वा ते हस्तयोः अर्पणं, हस्तयोः उपयोगं कुर्वन्ति स्म। अस्माकं हस्ताभ्यां कः उपयोगः? हस्ताभ्यां वयं किं कुर्मः? अधिकं कुर्मश्चेत् सर्वदा अस्माकं हस्तौ लैपटॉप मध्ये भवतः, नो चेत् मोबाइल मध्ये भवतः, तदपेक्षया अधिकम्, अथवा रिमोट मध्ये भवतः, तदपेक्षया अधिकं कार्यं वयं हस्ताभ्यां किमपि न कुर्मः। परन्तु हस्तौ च कर्मसु भगवतः प्रतिमायाः अभिषेकः, तदर्थं पुष्पपूजादीनाम् आहरणम्, अथवा अस्माकं गृहे यत् पूजामन्दिरमस्ति अस्ति चेत्, यदि पूजामन्दिरमस्ति तर्हि तस्य शुद्धिः, एते एतादृशेषु कर्मसु हस्तयोः उपयोगं यदि कुर्मः तर्हि हस्तयोः अर्पणं भगवति भवति। भगवान् अस्माकं कृते बुद्धिशक्तिं दत्तवान्। सर्वं वयं स्मरामः, परन्तु भगवतः विषये यः कोऽपि पृच्छति चेत् अहं कदाचित् मम बाल्यकाले अहं पठितवान्, इदानीं न स्मरामि इति वदामः। अतः यावत् शक्ति भगवतः विषये मननं कर्तव्यम्। यदि मननं कुर्मः तत् स्मरणरूपेण अस्माकं बुद्धौ तिष्ठति। स्मृष्टिः सतां दर्शनेस्तु भवत्तनूनां। भगवान् अस्माकं कृते दृष्टिं दत्तवान्। अस्मासु दृष्टिशक्तिः अस्ति इति कारणेन तस्य प्राशस्त्यं वयं न जानीमः। यः कोऽपि अन्धः अस्ति, वयं यदि अन्धं पश्यामः तदा ज्ञायते अरे दृष्टिशक्तेः प्रभावः कः अस्ति। तदर्थम् अहम् अप्लिकेशन् दत्तवान्, मम दृष्टिशक्तिः भवेत्, मम दृष्टिः भवेत् इति। परन्तु भगवान् अस्माकं कृते दत्तवान्, दृष्टिं दत्तवान् अस्ति। तर्हि दृष्टेः उपयोगः कदा भवति? तत्र तत्र गन्तव्यं, यात्रा कर्तव्या, तत्र तत्र गत्वा मन्दिराणि द्रष्टव्यानि, मन्दिरेषु भगवतः प्रतिमाः भवन्ति। यदा प्रतिमानां दर्शनं वयं कुर्मः तदा एव दृष्टेः सार्थक्यमस्ति, तदा एव भगवता दत्तायाः दृष्टेः अर्पणं भगवति भवति। एवं रीत्या अस्माकं जीवने यद्वयं न कुर्मः तत्सर्वमपि अस्माभिः कर्तव्यमिति यक्षौ अस्मान् बोधयतः, तथा अस्माकं जीवनं सार्थकं भवेत्। पुनः तमेव श्लोकं पठामि। किमर्थमित्युक्ते अयं श्लोकः अस्माकं मनसि भवेत्। श्लोकः मनसि नास्ति चेदपि चिन्ता नास्ति, श्लोकस्य यः अभिप्रायः अस्ति सः अस्माकं मनसि भवेत्। वाणी गुणानुकथने श्रवणौ कथायां हस्तौ च कर्मसु मनस्तव पादयोर्नौ स्मृत्यां शिरस्तव सुर प्रवर प्रणामे दृष्टिः सतां दर्शनेस्तु भवत्तनूनाम्। पुनः श्वः मिलामः। भगवतः कृष्णस्य पुनः अवतार विशेषान्
लीलाविशेषान् वयं जानीमः इत्युक्त्वा अत्रैव मम वाणीं उपसंहरामि। नमो नमः। धन्यवाद आचार्य। ధన్యవాదాలు ఆచార్య. आचार्य। ధన్యవాదాలు आचार्य। धन्यवादः। नमो नमः। धन्यवादः ధన్యవాదాలు. आचार्य। నమో నమః హరి ధన్యవాదాలు. ధన్యవాదాः ధన్యవాదాः धन्यवाद। धन्यवादः आचार्य।